ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं नान्गावद् स्कन्दम् अथ सप्तमोऽध्यायः। मैत्रेय उवाच इत्यजेनानुनीतेन भवेन परितुष्यता अभ्यधायि महाबाहो प्रहस्य श्रूयताम् इति श्रीमहादेव उवाच। नागं प्रजेशबालानां वर्णयेनानुचिन्तये देवमायाभिभूतानां दण्डस्तत्र धृतो मया प्रजापतेर्दग्धशीर्ष्णो भवद्वजमुखं शिरः मित्रस्य चक्षुषेक्षेत बाघं स्वं बर्हिषो भगः पूषातु यजमानस्य दद्भिर्जक्षतु पिष्टभुक् देवाः प्रकृतः सर्वाङ्गाः येम उच्चेषणं ददुः बाहुभ्याम् अश्विनोः पूष्णो हस्ताभ्यां कृतबाहवः भवन्त्वद्वर्यवश्चान्ये बस्तश्मश्रुर्भृगुर्भवेत्। मैत्रेय उवाच तथा सर्वाणि भूतानि श्रुत्वा मीडुष्टमोदितं परितुष्टात्मभिस्तात साधु साद्वित्यता ब्रुवन् ततो मीढ्वां समामन्त्र्य शुनासीराः सहर्षिभिः भूयस्तद्देवयजनं समीड्वद्वेदसो ययुः विदायकात्स्न्येन च तद् यदाह भगवान् भवः सन्दधुः कस्य कायेन सवनीय पशो शिरः सन्धीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सद्यः सुप्त इवोत्तस्तौ ददृशे चाघ्रतो मृडं तदा वृषध्वजद्वेष कलिलात्मा प्रजापतिः शिवावलोकादभवत् चरध्रध इवामलः भवस्तवाय कृततिः नाशक्नो धनुरागतः औत्कण्ठ्याद् बाष्पकलया सम्परेतां सुतां स्मरन् कृच्छ्राद् संस्तभ्य च मनः प्रेम विह्वलितः सुधीः शशंस निर्व्यलीकेन भावेनेशं प्रजापतिः। दक्ष उवाच भूयाननुग्रहाहो भवता कृतो मे दण्डस्त्वया मयि भृतो यदपि प्रलब्धः न ब्रह्मबन्धुषु च वां भगवन्नवज्ञा तुभ्यं हरेश्च कुत एव धृतव्रतेषु विद्या तपोव्रतधरान् मुखतस्म विप्रान् ब्रह्मात्मतत्त्वमवितुं प्रथमं त्वमस्राक् तद्ब्राह्मणान् परमसर्वविपत्सुपासी पालः पशून् इव विभो प्रगृहीतदण्डः योऽसौ मया विदिततत्त्वदृशा सभायां क्षिप्तो धुरुक्तिविशिगैरगणय्य अर्वाक् पतन्तमहर्हत्तमनिन्दया पादे दृष्ट्यार्द्रया स भगवान् स्वकृतेन तुष्येत्। मैत्रेय उवाच क्ष्माप्यैवं समीढ्वांसं ब्रह्मणा चानुमन्त्रितः कर्म सन्धानयामास सोपाध्यायर्द्विगादिभिः वैष्णवं यज्ञसन्तत्यै त्रिकपालं द्विजोत्तमाः पुरोढाशं निरवपन् वीरसंसर्गशुद्धये अध्वर्युनात्ततः विषा यजमानो विशाम्पते धिया विशुद्धया दध्यौ तथा प्रादुरबुद्धरिः तथा स्वप्रभया तेषां द्योत्ययन्त्या दिशो दश मुष्णं स्तेज उपानीतः
तार्क्ष्येन स्तोत्रवाजिना श्यामो हिरण्यरशनोऽर्कगिरीटजुष्टो नीलालकप्रमरमण्डितकुण्डलास्यः कम्पब्जचक्रशरचाबकतासि चर्म व्यघ्रैर्हिरण्मयभुजैरिव कर्णिकारः वक्षस्यधिश्रितवधूर्वनमाल्युधार हासावलोककलया रमयंश्च विश्वं पार्श्वभ्रमद्व्यजनचामर राजहंसः श्वेतातपत्रशशिनोपरि तमुपागतमालक्ष्य सर्वे सुरगणादयः प्रणेमुः सहसोत्थाय ब्रह्मेन्द्रत्रयक्षनायकाः तत्तेजसा हतरुचः सन्नजिह्वाः ससाध्वसाः मूर्ध्ना धृताञ्जलिपुटा उपतस्तो रादोक्षजम् अप्यर्वाग्वृत्तयो यस्य महित्वात्मभुवादयः यतामति गृह्णन्ति स्म कृतानुग्रहविग्रहम् दक्षो गृहीतार्हनसाधनोत्तमं यज्ञेश्वरं विश्वसृजां परं गुरुं सुनन्दनन्दाद्यानुगैर्वृतं मुदा गृह्णन् प्रपेधे प्रयतः कृताञ्जलिः दक्ष उवाच शुद्धं स्वधाम्युपरता किल बुद्ध्यवस्थं चिन्मात्रमेकमभयं प्रतिषिध्य मायां तिष्ठं स्तयैव पुरुषध्वमुपेत्य तस्याम् आस्ते भवान् अपरिशुद्ध इवात्मतन्त्रः ऋत्विज ऊचुः तत्त्वं न ते वयमनञ्जन रुद्रशापात् कर्मण्यवग्रहधियो भगवन् विदामः धर्मोपलक्षणम् इदं त्रिवृद्धत्वराख्यं ज्ञातं यथर्थमधिदैवमधो व्यवस्थाः सदस्य ऊचुः उत्पत्त्यद्वन्यशरण उरुक्लेशदुर्गेऽन्तकोग्रव्यालान्विष्टे विषयमृगदृश्यात्मगेहोर्वुभारः द्वन्द्वश्वभ्रे कलमृगभये शोकधावे आज्ञसार्थः पादौ कस्ते शरणद कदा याति कामोपसृष्टः रुद्र उवाच तव वरद वराङ्ग्रावाशिषेह किलार्ते ह्यपि मुनिभिरसक्तैः आदरेणार्हनीये यदि रचितधियं मा विद्यलोको अपविद्धं जपति न गणयेतत् त्वत्परानुग्रहेण भृगुर्उवाच यन्मायया गगनया अपहृतात्मबोधा ब्रह्मादयस्तनुभृतस्तमसि स्वपन्तः नात्मन् श्रितं तव विदन्त्याधुनापि तत्त्वं सोऽयं प्रसीदधु भवान् प्रणतात्मबन्धुः ब्रह्मोवाच नैतत्स्वरूपं भवतोऽसौ पदार्थ भेदाग्रहैः पुरुषो यावदीक्षेत् ज्ञानस्य चार्थस्य गुणस्य चाश्रयो मायामयाद्व्यतिरिक्तो यतस्त्वम् इन्द्र उवाच इदमप्यच्युत विश्वभावनं वपुरानन्दकरं मनोदृशां सुरविद्विक्षपणैरुधायुधैः भुजदण्डैरुपपन्नमष्टभिः पत्न्या ऊचुः यज्ञोऽयं तव यजनायकेन सृष्टो विध्वस्तः पशुपतिनाद्यदक्षकोपात् तं नस्त्वं शवशयनाभशान्तमेधं यज्ञात्मन्नलिनरुचादृशा पुनीः ऋषया ऊचुः
अनन्वितं ते भगवन् विचेष्टितं यदात्मनाचरसि हि कर्म नाज्यसे विभूतये यत उपसेदु ईश्वरीं न मन्यते स्वयमनुवर्ततिं भवान् सिद्धौचुः अयं त्वत्ततामृष्टपीयूषनद्यां मनोवारणक्लेशधावाग्निदग्धः दृशार्त्वावघाडो न सस्मारदावं न निष्क्रामति ब्रह्मसम्पन्नवन्नः यजमान्युवाच स्वागतं ते प्रसीदेश तुभ्यं नमः श्रीनिवास श्रियाकान्तयात्राहिनः त्वामृतेधीशनाङ्गैर्मकः शोभते शीर्षहीनः कबन्धो यथा पूरुषः लोकपालावुचुः दृष्टः किं नो दृग्भेरसद्ग्रहैस्त्वं प्रत्यग्द्रष्टा दृश्यते येन दृश्यं माया हि एषा भवदीया हि भूमन् यस्त्वं षष्ठः पञ्चभिर्भासि भूतैः योगेश्वरावूचुः प्रेयान्न तेऽन्योऽस्म्यमुतस्त्वयि प्रभो विश्वात्मनीक्षेन्न पृथग्य आत्मनः अतापि भक्त्येष तयोपधावताम् अनन्यवृत्यानुगृहाण वत्सल जगद्उद्भवस्थितिलयेषु दैवतो बहुविद्यमानगुणयात्ममायया रचितात्मभेदमतये स्वसंस्थया विनिवर्तितभ्रमगुणात्मने नमः ब्रह्मोवाच नमस्ते श्रितसत्त्वाय धर्मादीनां च सूतये निर्गुणाय च यत्काष्ठां नाहं वेदापरेऽपि च अग्निरुवाच यत्तेजसागं सुसंयुद्धतेजा हव्यं वहे स्वध्वर आज्यसिक्तं तं यज्ञियं पञ्चविधं च पञ्चभिः स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञं देवाऊचुः पुरा कल्पापाये स्वकृतं उदरीकृत्य विकृतं त्वमेवाध्यस्तस्मिन् सलिलउरगेन्द्रादिशयने पुमान् शेषे सिद्धैर्हृदि विमृशिताध्यात्म पदविः स एवाद्याक्ष्णोर्यः पतिचरसि भृद्यानवसिनः गन्धर्वाऊचुः अंशांशास्ते देवमरीच्याधये ये ते ब्रह्मेन्द्राद्या देवगणा रुद्रपुरोगाः क्रीडाभाण्डं विश्वमिदं यस्य विभूमन् तस्मै नित्यं नाथ नमस्ते करवाम विद्याधराऊचुः त्वन्माययार्तमभिपद्य कलेवरेऽस्मिन् कृत्वा ममागमिति दुर्मतिरुत्पत्ते स्वैः क्षिप्तोऽप्यसद्विषयलालसात्ममोहं युष्मत्कथामृतनिषेवक उद्व्युदस्येते ब्राह्मणाऊचुः त्वं क्रतुस्त्वं हविस्त्वं हुताशस्वयं त्वं हि मन्त्रस्तमिद्धर्भपात्राणि च त्वं सदस्यर्त्विजो दम्पती देवता अग्निहोत्रं स्वदा सोमाज्यं पशुः त्वं पुरागां रसाया महासूकरो दंश्रया पद्मिनीं वारणेन्द्रो यथा स्तूयमानो नदन्लीलया योगिभिः व्युज्जहर्तत्रयी गात्रयज्ञक्रतुः स प्रसीद त्वमस्माकमाकाङ्क्षतां दर्शनं ते परिभ्रष्टसत्कर्मणां कीर्त्यमाने नृभिर्नाम्नि यज्ञेश ते यज्ञविघ्नाः क्षयं यान्ति तस्मै नमः मैत्रेय उवाच
इति दक्षः कविर्यज्ञं भद्ररुद्रावमर्षितं कीर्त्यमाने हृषीकेशे सन्निन्ये यज्ञभावने भगवान् स्वेन भागेन सर्वात्मा सर्वभागभुक् दक्षं बभाष आभाष्य प्रीयमान इवानग श्रीभगवानुवाच अहं ब्रह्माच्च सर्वश्च जगतः कारणं परम् आत्मेश्वर उपद्रष्टा स्वयं ऋद्घविशेषणः आत्ममायां समाविश्य सोऽहं गुणमयीं द्विज सृजन् रक्षन् हरन् विश्वं दद्रे संज्ञां क्रियोचितां तस्मिन् ब्रह्मण्यद्वितीये केवले परमात्मनि ब्रह्मरुद्रौ च भूतानि भेदेनाज्ञोऽनुपश्यति यथा पुमान्न स्वाङ्गेषु शिरः पाण्यादिषु क्वचित् पारक्य बुद्धिं कुरुते एवं भूतेषु मत्परः त्रयाणाम् एकभावानां यो न पश्यति वैविधां सर्वभूतात्मनां ब्रह्मन् स शान्तिमधिगच्छति मैत्रेय उवाच एवं भगवतातिष्ठः प्रजापतिपतिर्हरिम् अर्चित्वा क्रतुना स्वेन देवानुभयतो यजते रुद्रं च स्वेन भागेन युपाधावत् समाहितः कर्मणो उदवसानेन सोमपानितरानपि उदवस्य सहर्द्विग्भिः सस्नाववभृतं ततः तस्माप्यनुभावेन स्वेनैवावाप्तराधसे धर्म एव मतिं दत्त्वा त्रिदशास्ते दिवं ययुः एवं दाक्षायणी हित्वा सती पूर्वकलेवरं जज्ञे हिमवतः क्षेत्रे मीनायाम् इति शुश्रुम तमेव दयितं भूयः आवृङ्क्ते पतिमम्बिका अनन्यभावैकगतिं शक्तिसुप्तेव पूरुषम् एतद्भगवतः शम्भोः कर्मदक्षाद्वरद्रुहः श्रुतं भागवताच्चिक्ष्यात् उद्धवान्मे बृहस्पतेः इदं पवित्रं परमीश चेष्टितं यशस्यमायुष्यमघोघमर्षणं यो नित्यधा कर्ण्यनरोऽनुकीर्तयेद् धुनोत्यघं कौरवभक्तिभावतः ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे दक्षयज्ञसन्धानं नाम सप्तमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।